ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवती अष्टादशाध्यायिनी मम्बत्वामनुसन्दधामि भगवत् गीते भवद्वेषिणीम्। नमोऽस्तुते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः वंशी विभूषितकरा नवनीरदाभात् पीताम्बराधरुणबिम्बफलाधरोष्ठात् पूर्णेन्दुसुन्दरमुखादरविन्दनेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने। आळंदी हे गाव पुण्यभूमी ठाव दैवताचे नाव सिद्धेश्वर इति उक्त्या अस्यां पुण्यभूम्यां आळंदी नगर्यां श्री ज्ञानराज महाराजानां कृपया आद्य वैशाख मासस्य कृष्णपक्षस्य अमावास्या अस्मिन् एव दिने स्वराज्य संस्थापकः छत्रपति शिवाजी महाराजानां राज्याभिषेकं बभूव। अतः अस्मिन् शुभ अवसरे अर्थात आंग्लगणनया 6 जून इत्यादि अस्मिन् एव दिने छत्रपति शिवाजी महाराजानां राज्याभिषेकं बभूव। अतः अस्मिन् शुभ अवसरे श्री गुरुवर्याणां चरणकमलं प्रणम्य अधुना श्रीमद्भगवद्गीतायां प्रथमाध्यायस्य प्रथम श्लोकस्य विचारं प्रस्तौमि। किन्तु किंचित तस्य पार्श्वभूमि पश्यामः। भगवद्गीता हिंदू धर्मस्य पवित्रो ग्रंथः अस्ति, किन्तु सर्वस्मिन् जगति वंदनीय अस्ति। तथा च सर्वेषाम् उपनिषदानां मंथनं कृत्वा भगवता श्रीकृष्णेन भगवद्गीता निर्मापिता। यदि श्रीमद्भगवद्गीता इति शब्दस्य पदच्छेद कुर्मः तदा श्रीमद्भगवद्गीता इति 3 पदानि सन्ति। श्रीमत् अर्थात श्री अस्य अस्ति इति श्रीमत्, भगवता अर्थात भागाः सन्ति अस्मिन् इति भगवत्। के भागाः? ज्ञानेश्वर महाराजानां प्रमाणम् अस्ति। आयिका यशस्वी औदार्य ज्ञान वैराग्य ऐश्वर्य हे 6 गुणवर्य वस्ती जेत मनोनी तो भगवंतु तेन भगवता प्रोक्ता कथिता इति श्रीमद्भगवद्गीता। अस्याः भगवद्गीतायाः महती श्री शांति ब्रह्म एकनाथ महाराजैः वर्णनं कृता। गीता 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 वाचे जे वदति नाही पुनरावृत्ती तया नरा
अथवा गीताशास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णोः पदमवाप्नोति भयशोकादिविवर्जितम् इति अस्याः भगवद्गीतायाः महती अस्ति। यदि कश्चनापि ग्रन्थे मनुष्यस्य प्रवृत्तिं भवितुं तस्य ग्रन्थस्य अनुबन्धचतुष्टयस्य आवश्यकता अस्ति। अनुबन्धचतुष्टय अर्थात् नानुबन्धं विना शास्त्रे यत्नं कोऽपि करोति अतस्तस्य अनुबन्धस्य शास्त्रप्रवर्तनाफलम्। अतः अनुबन्धः किं विषय अधिकारी विषयः फलं सम्बन्धश्च इति चत्वारः अनुबन्धचतुष्टयस्य समुदायः अस्ति। अत्र भगवद्गीतायाः अधिकारी कः अस्ति तस्य वर्णनं भगवता भगवद्गीतायाम् 18 अध्याये कृतम्। इदं ते न तपस्काय न भक्ताय कदाचन न चाशुश्रूषवे वाच्यं न च मां योऽभिसूयति। अर्थात इदं गुह्यतमं ज्ञानं न भक्ताय अभक्ताय न अतपस्काय न च अशुश्रूषवे वाच्यं न वाच्यम् इति अस्याः भगवद्गीतायाः अनधिकारी अस्ति। अवशिष्टं ये सन्ति ते अस्याः गीतायाः अधिकारी अस्ति। अनन्तरम् अस्याः गीतायाः विषयः कः अस्ति? ज्ञानकाण्डम्, उपासनाकाण्डं, कर्मकाण्डम् इति अस्याः गीतायाः विषयाः सन्ति। अनन्तरम् अस्ति फलं। फलं किम् अस्ति गीतायाः? श्रद्धावान् अनुसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणाम्। अर्थात मुक्ति तदनन्तरं पुण्यलोकानां तत्र प्राप्ति इति भगवद्गीतायां फलम् अस्ति। अवशिष्टः अस्ति सम्बन्धः। अत्र अधिकारी विषययोः प्राप्यप्रापकः सम्बन्धः विद्यते तथा च ग्रन्थ विषययोः प्रतिपाद्य प्रतिपादकः सम्बन्धः वर्तते इति गीतायाः अनुबन्धः चतुष्टयम्। अतः अस्यां भगवद्गीतायां प्रवृत्ति भवितुं केऽपि मनुष्यः प्रयत्नं कर्तुं शक्नोति। यदि अनन्तरं महाभारतकाले यत् युद्धं भीषणं विनाशकारी विध्वंसकः अर्थात 18 अक्षौहिणी सेना तस्मिन् युद्धे नष्टाः बभूव। किन्तु अस्य युद्धस्य कारणं किम् इति विचारं यदि कुर्मः तदा अस्मिन् जगति ये कलहाः सन्ति ते केवलं स्त्री, क्षेत्रं तथा च धनम् इति त्रीणि कारणानि कलहस्य सन्ति। अत्र भगवद्गीतायां महाभारतस्य युद्ध भवितुं स्त्री गौणरीत्या कारणमस्ति, किन्तु विशेषतः अत्र राज्यमेव कारणमस्ति। अर्थात पाण्डवाः यस्मिन् काले वनवासम् अज्ञातवासं च भुक्त्वा दुर्योधनं प्रति राज्यस्य याचनां करोति, किन्तु विनाशकाले विपरीतबुद्धिः
दुर्योधनः तस्य याचनां न स्वीकरोति किन्तु युद्धमेव स्वीकरोति। अतः उभयोः पक्षयोः सेना कुरुक्षेत्रे युद्धार्थं सज्जः अस्ति। तस्मिन् कुरुक्षेत्रे पाण्डवाः गताः, तदनन्तरं कौरवपक्षः अपि गतः। तत्र ते किं कृतवन्तः इति जिज्ञासायां धृतराष्ट्रः संजयं प्रति प्रश्नं पृच्छति। धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकः पाण्डवाश्चैव किमकुर्वत संजय। हे संजय, समवेताः युत्सवः मामकाः पाण्डवाः च एव धर्मक्षेत्रे कुरुक्षेत्रे किम् अकुर्वन्त किम् अकुर्वत् किम् अनुष्ठितवन्तः इति अस्य श्लोकस्य अन्वयः। संजय अर्थात रागादि दोषान् सम्यक् प्रकारेण जयति यः स संजयः। समवेताः अर्थात मिलिताः, युत्सवः योद्धुम् इच्छन्ति ये ते युत्सवः, मामकाः दुर्योधनादि प्रभृतयः, पाण्डवाः पण्डोः अपत्यं पुमान् इति पाण्डवाः, युधिष्ठिरादि प्रभृतयः। धर्मक्षेत्रे धर्मस्य क्षेत्रमिति धर्मक्षेत्र अर्थात अथवा धर्माय क्षेत्र इति धर्मक्षेत्रम्। कुरुक्षेत्रे कुरुवंशानां क्षेत्रमिति कुरुक्षेत्रे, तस्मिन् कुरुक्षेत्रे किम् अकुर्वत् किम् अनुष्ठितवन्तः इति सामासिकः यौगिकः अर्थः। अत्र धृतराष्ट्र अर्थात धृतं राष्ट्रमान्यायेन येन स धृतराष्ट्रः स संजयं प्रति भाष्यते, अर्थात तस्मिन् मनसि जिज्ञासा भवति, शंका भवति, शंका जायते। धर्मक्षेत्रे गताः पाण्डवाः कौरवाः च, तत्र ये पाण्डवाः सन्ति ते धार्मिकाः अस्ति। अतः उभयोः पक्षयोः हिंसा क्षयात् अथवा कुलक्षयात् पाण्डवाः युद्धात् निवृत्तं भवति वा धर्मक्षेत्रस्य सामर्थ्यात् दुर्योधनस्य मनसि सद्भावना उत्पन्नं भूत्वा स पाण्डवान् प्रति तस्य तेषाम् अर्धं राज्यं ददाति वा इति शङ्कायाम् अत्र धृतराष्ट्रः संजयं प्रति प्रश्नं करोति। यदि अस्य व्युत्सवः इति पदस्य मामकाः इति पदेन अत्र अन्वयं भवितुं शक्नोति, यतोहि युत्सु अर्थात योद्धुम् इच्छन्ति, युद्धस्य इच्छा कुर्वन्तः ये ते विशेषतः कौरवाः एव सन्ति। पाण्डवास्तु युद्धस्य इच्छां करोति, किन्तु अनिच्छन्नपि ते युद्धार्थं प्रवृत्तः अस्ति। अनन्तरं धर्मक्षेत्र इति पदस्य द्विविधं समासं भवति। प्राग् वयं कृतं एकः षष्ठी तत्पुरुष समासः, अपरः चतुर्थी तत्पुरुष समासः। यदि उभयोः समासयोः विचारं कुर्मः
तदा उभयोः समासयोः विशेषतः अत्र अस्ति। अर्थात् धर्मस्य क्षेत्रम् इति षष्ठी तत्पुरुष समासः वयं कुर्मः तदा मीमांसकानां धर्मस्य या व्याख्या कृता यागादिरेव धर्मः तस्य लक्षणमात्र घटकीभूतं भवति। अर्थात् कुरुक्षेत्रे तत्र तस्मिन् स्थाने देवताः तत्र यज्ञं कृतवन्तः, अर्थात् यज्ञं यागादिरेव धर्मः अत्र लक्षणं घटकीभूतं भवति। अनन्तरं वैशेषिकानां यदि चतुर्थी तत्पुरुष समासं कुर्मः तदा वैशेषिकानां या धर्मस्य व्याख्या कृता यतो वा अभ्युदय निःश्रेयस सिद्धिः स धर्मः तस्य लक्षणमात्र घटकीभूतं भवति। यतोः अर्थात् यस्मात् अर्थात् कुरुक्षेत्रात् अभ्युदय अर्थात् उत्कर्षः भगवतः वचनमपि अस्ति, हतो वा प्राप्यसि स्वर्गं जित्वा वा भोक्ष्यसि मह्यम्। यदि अत्र जयं भविष्यति तदा अत्र पृथ्व्याः राज्यं भोक्ष्यसि, अर्थात् उत्कर्षः भवतः भविष्यति इति धर्मस्य व्याख्या भवति, लक्षणं घटकीभूतं भवति। तथा च यतो अभ्युदय निःश्रेयस अर्थात् स्वर्गं प्राप्ति, हत्वा वा प्राप्यसि स्वर्गं। यदि हत्वा वा प्राप्यसि स्वर्गं तदा स्वर्गं गमिष्यति तथा तत्रापि सुखं भोक्ष्यसि। अतः अत्रापि धर्मस्य लक्षणं घटकीभूतं भवति। अनन्तरं धृतराष्ट्रः यः प्रश्नं संजयं प्रति पृष्टं तस्य उत्तरं संजयः द्वितीय श्लोके ददाति। तस्य विचारं श्वः करोमि।